ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। श्रीकण्ठभाष्यम्। स्वाध्यायविधिः इत्यत्र स्वाध्यायविधेः क्रमनियमस्य उपोद्बलकत्वेन या श्रुतयः अत्र प्रस्तूयन्ते श्रीकण्ठाचार्येण तासाम् एकैकं कृत्वा तासां तत्र विप्रतिपत्तयः उपस्थाप्यन्ते। तदनन्तरं तेषां समाधानं जातं। तस्माद् अध्ययनविधेः तव्यप्रत्ययोपात्त अक्षरावाप्तिफलकत्वम् एव युक्तम्। एतावता अनेन कः अप्पय्यदीक्षितमहाभागेन राद्धान्तितं यत् अध्ययनविधेः तव्यप्रत्ययोपात्त अक्षरावाप्तिफलकत्वम् एव युक्तम्। न चैवं सति स्वाध्यायस्य उद्देश्यत्वात् स्वीयत्वविशेषणा अविवक्षा प्रसंगात् सर्वशाखानां मध्येतुम् अशक्यतया संकोचापेक्षासत्वेन उद्देश्यस्यापि विशेषणसहिष्णुत्वात् यस्य उभावो अग्नि अनुगतौ अभिनिम्रो चेद अभ्युदयाद् वा पुनराधेयं तस्य प्रायश्चित्तिः इत्यत्र निमित्तान्तर्गततया उद्देश्य विशेषभूतस्य अपि अग्नि उभयत्वस्य आधानेन ये प्रायश्चित्तीयं भवति तस्य कृते पुनः अग्नेराधानं भवति। उभयत्वस्य आधानेन अग्निद्वयोत्पादकत्वात् स्वाभाव्येन एकस्य अग्नेरुत्पादयितुम् अशक्यतया विवक्षितत्वस्य पुनराधेयम् ओदनवत् इत्यधिकरणे। तो तद्वदत्र एकशाखायाः स्वाध्यायो ध्येतव्यः एवं सति स्वाध्यायस्य उद्देश्यत्वात् स्वीयत्वं तेन स्वाध्यायः इत्यस्मिन् पदे यत् स्वपदं भवति स्वीयत्वं तेन स्ववेदशाखायाः शाखानां तत्र सर्वशाखानां मध्येतुम् अशक्यतया संकोचापेक्षा सत्वेन उद्देश्यस्यापि विशेषणसहिष्णुत्वात् तत्र उदाहरणं दीयते। स्वाध्याय इति पदेन स्वीयत्वात् स्वीयत्वं किं स्वीयत्वं स्ववेदशाखाध्ययनं तत् स्वीयत्वम् एव कथं तत्र सर्वेषामेव शाखानाम् अध्ययने अशक्यत्वात्। वराह गृह्यसूत्रे प्रतिवेदाध्ययनविधानं प्रतिवेदोपनयनं भवति। आदौ ऋग्वेदे उपनीयः गर्भादशमे वर्षे ऋग्वेदीये ऋग्वेदम् अधीत्य तदनन्तरं यजुर्वेदे उपनयनं भवति। तदनन्तरं भवति सामवेदे। तत्रापि तत्तत् शाखानुरोधेन एकैकस्य वेदस्य सर्वापि शाखाः अध्येतुं न शक्यन्ते। अत्र जैमिनीय उदाहरणं प्रस्तूयते पुनराधेयमोदनम् इत्यध्यकरणे। निर्णीतत्वात् तस्मात् अध्ययनमात्रवत् इति पुरुषार्थाधिकरण सूत्रस्वारा स्यात् च अक्षरावाप्तिफलोऽध्ययन विधिर्न तु अर्थज्ञानफलः। तो अक्षराव्याप्तिफलः अध्ययन विधिः अर्थज्ञानफलम् अक्षरग्रहणम् अक्षरावाप्तिः किम् अर्थज्ञानफलम् अक्षराव्याप्तिः एवं तारतम्यः भवति। अर्थज्ञानफलम् अक्षराव्याप्तिः और पूजितविचारः अर्थज्ञानफलः। अर्थज्ञानफलत्वस्य अभावे तदुपयोगीनां व्याकरणादीनां मङ्गत्वं न स्यात्।
इति चेत् न। यदि अर्थज्ञानफलत्वम् अध्ययनं न भवति अर्थज्ञाने उपयोगिनां व्याकरणादीनां वैयर्थ्यं स्यात्। अक्षरज्ञानेऽपि शिक्षायाः न ज्ञानं तु अपेक्षते एव। अक्षरज्ञान अपेक्षा वर्तते। शिक्षा अक्षरवर्णोच्चारण शिक्षा तत्र वैदिकानाम् उदात्तानुदात्त स्वरित प्रवृत्तीनाम् उच्चारणे शिक्षायाः ज्ञानम् अनिवार्यम्। अक्षरग्रहणमपि शिक्षा इति शिक्षायाः वेदाङ्गत्वं विना न भवति, वेदाङ्ग शिक्षायाः विना न भवति। अर्थज्ञाने तु व्याकरणम् अनिवार्यं, व्याकरणादीनाम् अङ्गत्वं न स्यादिति चेत् न। वेदाङ्गत्वं हि तेषां स्मृतं नाध्ययनाङ्गत्वम्। इदानीं व्याकरणादीनां वेदाङ्गत्वम् एव, वेदाङ्गानि सन्ति। व्याकरणं वेदाङ्ग एव, न तु अध्ययनाङ्गम्। न तु अध्ययनाङ्गत्वं, वेदाङ्गत्वं तु तेषाम् अध्ययनस्य अर्थज्ञानफलत्वाभावेऽपि युज्यते। अधीयतां व्याकरण वेदाङ्गत्वं भवति पृथक्, तत् अनिवार्यं नास्ति अध्ययनकाले। और वेदाङ्गत्वम् अध्ययने अर्थज्ञानफलत्वाभावेऽपि युज्यते। कथम् आधानसंस्कृतस्य अग्नेः क्रतुषु इव अध्ययनसंस्कृतस्य वेदार्थज्ञानात् उपयोगात् अक्षरावाप्तिफलो अध्ययनविधिर्नार्थज्ञानफलः। यथा आधानसंस्कृतस्य अग्नेः क्रतुषु इव, यज्ञादौ संस्कृतस्य अग्नेराधानं भवति, अग्न्याधाने तत्र अग्नेः संस्कृतम् आधानस्य पूर्वं भवति, पश्चात् वा संस्कारः, अग्नेः संस्कारः। आधानं पूर्वं वर्तते, आधानं न, संस्कारः आधानात् पूर्वमेव संस्कारः भवति। दिवाकर महाभागः दिवाकर महाभागाः जानन्ति। जी स्वामी चरण। अग्नेः अग्निसंस्कारः आधानात् पूर्वं भवति, पश्चात् वा? आधानात् पूर्वम् अपि भवति। तान्त्रिकहोमे तु वागीश्वरी गर्भे कस्यापि संस्कारात् गर्भाधानादिकं भवति। कस्यापि संस्कारात् पूर्वमेव अग्निस्थापनं भवति। क्रव्यादंशः पूर्वमेव निस्सार्यते, पश्चात् वा? गृहादेव नीयन्ते। अच्छा, आधानात् पूर्वमेव। जी। अर्थज्ञानफलत्वस्य अभावे अत्र उदाहरणं दीयते। यथा आधेयस्य आधानवत् आधानेन किं वर्तते, आधान अग्नेः आधान संस्कृतस्य अग्नेः यद् आधानरूपसंस्कृतस्य अग्नेः क्रतुषु, यथा क्रतुषु वेदेषु आधानसंस्कृतस्य अग्ने आधानादिविधौ आधानसंस्कृतं, तत्र वैदिकेषु अपि भविष्यति कश्चित् आधानसंस्कारः। क्रतुषु अध्ययनसंस्कृतस्य वेदस्य अर्थज्ञानात् उपयोगात् अक्षरावाप्तिफलो अध्ययनविधिः नार्थज्ञानफलः। वेदाध्ययनस्य अक्षरज्ञानफलम्, अक्षरज्ञानमेव तावद् वेदाध्ययनस्य फलं भवति, अर्थज्ञानफलं न भवति, फलः न भवति। अतो अध्ययनविधिना तावद् विचारः कर्तव्यतया नाक्षिप्यते, नापि कृतविधिभिः तत्तदनुष्ठानकालापेक्षितस्य तत्तद् ज्ञानस्य कल्पसूत्रोक्त सूत्र उपदृष्टवचनादिभिरपि संभवात्।
तस्मात् वेदार्थ विचार कर्तव्यतायाम एव न मानम दूरे कर्म ब्रह्म विचारयोः क्रम नियम इति आकांक्षा आह यदिति। तो एवं ये एतावता वादिना शंका क्रियते कि वेदार्थ विचार कर्तव्यतायाम एव मानम नास्ति। प्रमाणेन वेदः तत्र प्रत्यवायः अपि वर्तते। वेदस्य यो अर्थः गुरुपरम्परातः यस्य पदस्य यो अर्थः पतति स एव अर्थः यथावत् स्वीकार्यम्। व्याकरणादिविधौ समनः कल्पितेन वेदस्य अर्थेन प्रत्यवायः भवति, नारकी भवति। तो एनमुद्दिश्यवादी प्रत्याक्षेपति तस्मात् वेदार्थ विचार कर्तव्यतायामेव मानं नास्ति, अर्थविचारस्य कर्तव्यतायामेव कश्चित् प्रमाणं नास्ति। दूरे कर्म ब्रह्म विचारयोः क्रम नियम, यदि अर्थज्ञाने नियमः नास्ति अनंता वै वेदाः तत्र भाष्यादि सायण उव्वट महीधर इत्यादीनां मतमपि सर्वेभ्यः न स्वीक्रियते। एक कांची मठात् एव आसीत् चंद्रशेखरेन्द्र सरस्वती महाभागानां कश्चित् लेखः मया अधीतः। तत्र वेदस्य एकस्तु प्रतिपदार्थः भवति। प्रतिपदार्थस्य परंपरा इदानीं न उपलभ्यते। एकैकस्य पदस्य पृथक् पृथक् अर्थः, तस्य अर्थस्य परंपरातः यस्य पदस्य यो अर्थः पतति सैव स्वीकार्यम्। प्रातिशाख्य और भवति व्याकरणादिरीत्या यद् भवति तत्तु मनुष्याणां तत्र अर्थ ऊहा भवति, तन्न करणीयं, निषिध्यते। यथा जातं जातं विन्दते इति जातवेदः, भवता ठ्यते जातवेदसे सुनवाम जातवेद सुनो सोमराति यतो निदहति वेदः पुनः परिषदि जातवेदः किं तो सर्वेभ्यः निघण्टु इत्यादि निरुक्तिरीत्या जातवेदः अग्निर्भवति। जातं जातं विन्दते इति जातवेदः, जातवेदः अग्निः। सा यदब्रवीत् जातं जातं विन्दते इति जातवेदः ततस्य जातवेदस्यत्वम् अभवत्। एवं यत् मंत्ररहस्यं ब्राह्मणारण्यकेषु यस्य पदस्य यो अर्थः भवति सैव स्वीकार्यं भवति। न्यायव्याकरणरीत्या यद्वा कोशादिरीत्या वैदिकानां पदानाम् अर्थः न लगति। तो अत्र अस्मिन् विषये अर्थज्ञानं स्यादेव इति अस्मिन् विषये कश्चित् प्रमाणं नास्ति। वादिना आशंक्यते दूरे कर्म ब्रह्म विचारयो नियम अर्थज्ञाने सति एव तु ब्रह्म विचारः पूजित विचारः भविष्यति मीमांसायाः। तत्र ब्रह्म विचार मीमांसायाः क्रमनियमस्य तु वार्ता एव दूरम् इत्याकांक्षा आह यदिति। अग्रे पठ्यतां भाष्यं। यद्यप्यक्षरग्रहणमात्र पर्यवसायित्वम् अध्ययन विधेः अत्र यद्यप्यक्षरग्रहणमात्र पर्यवसायित्वम् अध्ययन विधेः तथापि विचारयोः न प्रवृत्ति असंभवः। सांगाध्ययनेन आपाततः पदार्थमात्र प्रतीतेः तदनु ब्रह्मस्थूलोपासन ज्योतिष्टोमादि विधायकानां वाक्यानां सूक्ष्मोपासन भूत तद दहरादि विद्या विधायकानां च परस्पर विरोधाभासं पश्यन् तद्विचारे पुरुषार्थाकांक्षी पुरुषः स्वयमेव प्रवर्तते। पुरुषः स्वयमेव प्रवर्तते। विचारे पुरुषार्थाकांक्षी पुरुषः स्वयमेव प्रवर्तते। तत्र ब्रह्मविचारस्य तु अस्ति विचार्यं ब्रह्मवेदतः सन्देहाच्च फलावाप्तेः। तत्र फलं भवति, फलं ब्रह्मसंस्थो तत्संस्थो अमृतत्वमेति अमृतत्वादिफलं भवति। आत्मत्व विषये संदेहः भवति एव सर्वेषाम्। अतएव ब्रह्मविचारे यः पुरुषार्थः, यः पुरुषार्थाकांक्षी पुरुषः तस्य तत्र प्रवृत्तिः स्वयं भवत्येव।
यदि इति स्थूलोपासनानि बाह्यवत् मुक्तौ ज्ञानद्वारकत्वात् च बहिरङ्गसाधनानि सूक्ष्मोपासनानि आन्तरत्वात् मुक्तौ कर्मवत् व्यवहितसाधनत्वाभावात् च अन्तरङ्गसाधनात् इति परस्पर। स्थूलोपासनानि बाह्यत्वात्, स्थूल उपासनानि बाह्यत्वात् मुक्तौ ज्ञानद्वारकत्वात् च बहिरङ्गसाधनानि सूक्ष्मोपासनानि आन्तरत्वात् मुक्तौ कर्मव्यवहितसाधनत्वाभावात् च अन्तरङ्गसाधनानि सूक्ष्म उपासनानि अन्तरङ्गसाधनानि इति एतावता उक्तं। परस्पर इति यं हवै परस्परेति परस्पर विरोधाभासं पश्यन् यद् सूक्ष्मोपासनाभूत धरादिविद्या विधायकानां, स्थूलोपासने ज्योतिषोमादिविधायकानां, आदित्यो यूपः इत्यादिवत् तत्र ज्योतिष्ठोमादिविधायकाः विधायकानि वाक्यानि सन्ति स्थूलोपासना परा। वही और दहरादि विद्या उपासकानां सूक्ष्मोपासना परा। अन्तरत्वात् मुक्तौ कर्मवद् व्यवहित साधनत्वा भावात् च मुक्तौ कर्मवद् व्यवहित साधनत्वा भावः तेषां स्थूलोपासनानां च अन्तरंग साधनानि। अंतरंग साधनानि इदानीम् उच्यन्ते परस्पर इति। अक्षय्यं हवै चातुर्मास्याजिनः सुकृतं भवति तद्यथेह कर्मचितो लोकः क्षीयते तथैवात्र किं मलं किमजिनं किमुश्मश्रूणि किं तपः पुत्रं ब्रह्माणमिच्छध्वं स वै लोको वदावदः किं प्रजया करिष्यामो येषां नोयमात्मा इत्यादि येषां नोयमात्मा यं लोकः इत्यादीनां कर्मब्रह्मकाण्डगतवाक्यानां वस्तुतो विरोधरहितानाम् अप्यापाततः प्रतीयमानो विरोधः परस्पर विरोधाभासः। कथं विरोधाभासः? अक्षयं हवै चातुर्मास्याजिनः सुकृतं भवति। चातुर्मास्याजिनः सुकृतं भवति। चातुर्मास्य यज्ञमेव तस्य फलम् अक्षयं भवितुं न शक्नोति। विरोधः किं? तद्यथेह कर्मचितो लोकः क्षीयते तथैवामुत्र विरोधायाति न वा? अपरे किं नु मलं किमजिनं किं श्मश्रूणि मलं ये बिभ्रयात् मलं दतः इति ब्रह्मचारिणां पटूनां भवति नियमः। किं नु मलं किमजिनं ये ब्रह्मचारी जटिलः स्यात् इत्यादि नियमोपेतः यः ब्रह्मचारी भवति। किं तपः पुत्रम् एभ्यः इदानीं समावर्तनात् केशान्त संस्कारानन्तरं इदानीं गृहस्थे स्नातकः प्रेर्यते तदानीन्तनं वाक्यं किं नु मलं किमजिनं किमुश्मश्रूणि किं तपः पुत्रं ब्रह्माणमिच्छध्वम् आचार्यस्य आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सीः प्रजातन्तुं मा व्यवच्छेत्सीः पुत्रं ब्रह्माणमिच्छध्वम् ये इत्येव अस्य अर्थः। ये तपसा किं श्मश्रू पालनेन किं मलस्य धारणेन किं ब्रह्माणम् इच्छध्वं स वै लोको वदावदः अवदः वदः स एव पुत्र एव लोकः। आत्मा वै पुत्र किं आत्मा वै पुत्र नाम इति आत्मैव जायते इति श्रुति इति। आत्मैव पुत्ररूपेण जायते तो पुत्र एव आत्मा। एकः तस्य विरोधः किं? विरोधः वर्तते विरोधाभासं। किं प्रजया करिष्यामो येषां नोयम् आत्मा अयं लोकः। पुरा ब्राह्मणाः न विवक्षन्ति स्म, विवाहं न इच्छन्ति स्म। किं प्रजया करिष्यामो येषां नोयमात्मा अयं लोकः। तो विरोधः आयाति। कर्मब्रह्मकाण्डगतवाक्यानां वस्तुतो विरोधरहितानाम् अपि आपाततः प्रतीयमानो विरोधः। तत्र विरोधाभास एव।
चेत् श्रुतिः भगवती आप्तप्रमाणं तत्र विरोधाभासः तत्र न शङ्कितव्यम्। यथा उन्मत्तप्रलापः भवति, बुद्धं बहु भासते, म्लेच्छानां वाक्येषु किं भवति? गोमांसभक्षको यस्तु विरुद्धं बहु भाषते, उच्चाचार सर्वाचार परिभ्रष्टः स वै म्लेच्छ इति स्मृतः। तो विरुद्धभाषणे म्लेच्छवाक्यादिवत् वेदवाक्येषु एवं विधः दोषः समायास्यति। कथं दिवाकर जी? अतएव शिवार्गमणि दीपिकाकारः कथयति तत्र विरोधः नास्ति, किन्तु विरोधस्य आभासमात्रं वर्तते। आभासमात्रं वर्तते। प्रतीयमानो विरोधः परस्परविरोधाभासः इदम् उपलक्षणम्। परस्परविरोधाभासं पश्यन् तद्विचारे पुरुषार्थाकांक्षी पुरुषः पुरुषः स्वयमेव प्रवर्तते। तत्र कश्चित् अस्य ज्ञानबन्धापेक्षः यथा स्वतः एव यः अमृतत्वम् इच्छति, यद्वा आत्मज्ञानम् इच्छति तेन वा अमृतत्वम् इच्छति, तद्वत् तद्विरोधाभासं पश्यन् तद्विचारे पुरुषार्थाकांक्षी तत्र अधिकारः भवति सामर्थ्येन अर्थित्वेन। तो अर्थित्वं पुरस्कृत्य जनः पुरुषः स्वयमेव तस्मिन् पुरुषार्थे प्रवर्तेत। विरोधाभासोऽपि द्रष्टव्यः। तत्र कथयति स्वयमेव एकस्मिन् काण्डे इदमुपलक्षणम् एकैकस्मिन्नपि काण्डे उदितानुदित होमादि वाक्यानाम् एकैकस्मिन्नपि वाक्ये तत्तद् अधिकरण प्रदर्शनीय पूर्वपक्ष सिद्धांत युक्तिलेशावलम्बनेन प्रतीयमानानाम् अर्थानां च विरोधाभासोऽपि द्रष्टव्यः। तो एकस्मिन् एव काण्डे तत्र विरोधाभासः भवति। ये उदितानुदित होम किं वर्तते? उदिते जुहोति अनुदिते जुहोति इत्यादिवत् एकस्मिन् षोडशीम् अतिरात्रं गृह्णाति, षोडशीम् अतिरात्रं न गृह्णाति इत्यादिवत् तत्र एकैकस्मिन् वाक्ये तत्तदधिकरण प्रदर्शनीय पूर्वपक्ष सिद्धांत युक्तिलेशावलम्बनेन तत्र तत् अधिकरणे यत् पूर्वपक्ष सिद्धांत इति भेदं युक्तिलेश तस्य अवलम्बनेन प्रतीयमानानाम् अर्थानां च विरोधाभासोऽपि द्रष्टव्यः एकस्मिन् एव काण्डे। ननु एवं भूतविरोधाभास निरासार्थे विचारे कृते कः पुरुषार्थो लभ्यते? तद्विद्यानुष्ठान सिद्धिरिति चेत् न। यदि अस्य विरोधाभासस्य निरासार्थं यदि विचारः क्रियते तो तेन पुरुषार्थ प्राप्तिर्भविष्यति न वा? कः पुरुषार्थः लभिष्यति? क्रतु विद्या अनुष्ठान सिद्धिः इति चेत् तेन पुरुषार्थः क्रतु विद्या अनुष्ठान सिद्धिः रूप पुरुषार्थः तेन प्राप्यते इति चेत् न। सकल वेदार्थ निर्णायक न्यायाभिज्ञैरमहर्षिभिः प्रणीतानि कल्पसूत्राणि विद्यानिर्णायकानि वासिष्ठादीनि कल्पानि चाधीतवतां विचारित सकलमीमांसा द्वय निरूपित न्याय निकुरुम्बैर् उपदृष्टभिः अधिष्ठातानां वा तदुक्तार्थेषु आप्तोक्तत्व विश्वासाद एव प्रतीयमान विरोधानां केचन परिहारः सन्ति इति निश्चयेन क्रतुषु विद्यासु च प्रवृत्ति उपपत्तेरिति चेत् उच्यते। तो विद्यासु और यज्ञेषु निश्चयेन तत्र प्रवृत्तिः भविष्यति, अतएव विरोधाभासयुतानां वाक्यानां विचारः अनिवार्यम् इति चेत् तेन विद्यानुष्ठान सिद्धिः क्रतु विद्या अनुष्ठान सिद्धिर्भविष्यति विचारेण। वादी आशंकते विचारे कृते कः पुरुषार्थः लभ्यते? तस्य उत्तरं यदि स्वयं वादी उत्तरं ददाति क्रतु विद्या अनुष्ठान सिद्धिः। यदि क्रतु विद्या अनुष्ठान सिद्धिः अत्र विचारस्य फलं पुरुषार्थः,
तन्न कथं नहि सकल वेदार्थ निर्णायक न्यायाभिज्ञेन महर्षिभिः प्रणीतानि ये कल्पसूत्राणि कल्पसूत्रेषु यत् कल्पसूत्रे यत् प्रणीतं तेस्तत् सर्वं केन कृतं वेदस्य निर्णायक न्यायाभिज्ञैः महर्षिभिः कल्पसूत्राणि प्रणीतानि और वसिष्ठादीनि कल्पानि च अधीतवतां विद्यानिर्णायकानि वसिष्ठादीनि कल्पानि च अधीतवतां विचारित सकलमीमांसाद्वय निरूपत न्याय निकुरं वैर उपदृष्टिभिरधिष्ठातानां वा तदुक्तार्थेषु आप्तोक्तत्वविश्वासादेव प्रतीयमान विरोधी अध्ययन संस्कृत स्वाध्यायो प्रतिमान विरोध्यध्ययन संस्कृतः स्वाध्यायो भूतभावी उपयोगं हि द्रव्यं संस्कारमर्हति इति न्यायेन आधान संस्कृतो अग्निरिव भूतोपयोगराहित्यात् क्वचित् भावी उपयोगम् अपेक्षमाणः फलान्तरोपयोगिनी भृतगाध्यापनादिवत् फलान्तरोपयोगिनी भृतगाध्यापनादिवत् प्रतिषेधरहिते यत्र यत्र कार्ये समर्थत्वेन अवधार्यते तत्र सर्वत्रापि वस्तु सामर्थ्य लक्षणेन लिंगेन नियुज्यते। तो फलान्तरोपयोगिनी फलान्तरोपयोग भृतगाध्यापनं भवति फलान्तरं तत्र द्रव्य दक्षिणादिलाभः भृतगाध्यापकाय दक्षिणा दीयते तो दक्षिणापि लाभः भवति और ब्राह्मणस्य अध्यापनं तद् यद् धर्म तस्य धर्मः अपि भवति। अध्ययन संस्कृत स्वाध्यायो भूत भावी उपयोगं हि द्रव्यं संस्कारमर्हति इति न्यायेन भूत भावी उपयोगं तस्य संस्कारः भवति संस्कारं भवति इति न्यायेन संस्कारः भवति इति न्यायेन आधान संस्कृतो अग्निरिव भूतोपयोगराहित्यात् क्वचित् भूतोपतस्य भूते संस्कृतस्य पुरा असंस्कृतावस्थायां यद् भवति तदानीं तस्य उपयोगः न भवति भावी उपयोगम् अपेक्षमाणः क्वचित् तस्य भूतोपयोगित्वं तु नास्ति एव भूतभावी उपयोगं हि द्रव्यं संस्कारमर्हति तत्र तत्र भूतोपयोगित्वं नास्ति भावी उपयोगम् अपेक्षमाणः फलान्तरोपयोगिनी फलान्तरोपयोगिनी भृतगाध्यापनादिवत् प्रतिषेधरहिते एकस्तु अध्यापनं भवति छात्रस्य विद्याग्रहणादि रूपाध्यापनं भवति द्वितीयः भवति वित्तोपार्जनाय फलान्तरोपयोगः भवति भृतगाध्यापनादिवत् प्रतिषेधरहिते यत्र यत्र कार्ये समर्थत्वेन अवधार्यते तत्र सर्वत्रापि वस्तु सामर्थ्य लक्षणेन लिंगेन विनियुज्यते। प्रतिषेधरहिते यत्र यत्र कार्ये समर्थत्वेन अवधार्यते तत्र सर्वत्रापि वस्तु सामर्थ्य लक्षणेन वस्तुगत्या लक्षणेन लिंगेन विनियुज्यते। स्वाध्याय अध्ययन संस्कृतः स्वाध्यायः नहि आधान संस्कृतस्य अग्नेर् यद आहवनीये जुहोति इत्यादि वाचनिक विनियोगवत् अस्य क्वचित् वाचनिक विनियोगो अस्ति। कस्य अध्ययन संस्कृत स्वाध्यायस्य यत्र स्वाध्याय इत्यस्य प्रकरणं भवति येन तन्निराकाङ्क्षीकृत सन् अयं लिंगादन्यत्र न विनियुज्येत तथा च अध्ययन संस्कृते स्वाध्याये सति संभवत उपायान्तरे तथा ये किं भूयः अध्ययन संस्कृते स्वाध्याये सति असंभवत उपायान्तरे अस्मिन् उपायान्तरः न संभवति तो धन्यं यशस्यम् आयुष्यं पुण्यं स्वर्गापवर्गदं धारणं धर्मशास्त्रस्य वेदानां धारणं तथा त्रिभिः अनश्नत पारायणैः पूतो भवति इत्यादि वचनावगत फलान्तरोपयोगे धारणा पारायणादि कार्य इव कर्मज्ञानानुष्ठानद्वारा
अभ्युदयश्रेयसोपयोगिनी अर्थज्ञाने संभवत् वेदार्थ संग्राहक पौरुषेय ग्रंथादि उपायांतरे अपि अयं विनियुज्यत एव। यत्पुरा पृच्छ्यते कि अध्ययन संस्कृते स्वाध्याये यत् उपायांतरेण यत् न संभवति तस्य यथा वेदस्य धारणम् और वेदस्य पारायणम् अस्य फलवत् निश्रेयसोपयोगिनी अर्थज्ञाने संभवत् वेदार्थ संग्राहक पौरुषेय ग्रंथादि उपायांतरे अपि अयं विनियुज्यत एव सामर्थ्याविशेषात्। तो अत्र यत् अस्य पक्षः आसीत् उपायांतरे उपायांतराणां तथा च अध्ययन संस्कृते स्वाध्याये सति असंभवदुपायांतरे धन्यं यशस्य मायुष्यं पुण्यं स्वर्गापवर्गदं धारणं धर्मशास्त्रस्य वेदानां धारणं तथा। तो यत्र धर्मशास्त्रस्य धारणम् अपि अनुरूपं फलम्। धर्मशास्त्रेपि वेदार्थ एव तावत् संगृहीतं भवति। तो त्रिभिर् अनश्नत् पारायणैः पूतो भवति। वेदस्य अनश्नत् अनाशकेन त्रिवारं यदि पारायणं कृतं तेन जनः शुध्यति इत्यादि वचन अवगत फलान्तरोपयोगे धारण पारायणादि कार्य इव धर्म ज्ञानानुष्ठानद्वारा अभ्युदय निश्रेयसोपयोगिनी अर्थज्ञाने संभवत् वेदार्थ संग्राहक पौरुषेय ग्रंथादि उपायांतरेपि अयं विनियुज्यत एव सामर्थ्याविशेषात्। तत्र सामर्थ्यस्य तत्र प्रसंगः नास्ति। सामर्थ्याविशेषात् अर्थित्व सामान्यात्। तो ये अर्थज्ञाने वेदार्थ संग्राहक पौरुषेय ग्रंथादि उपायांतरेपि अयं विनियुज्यत एव। तत्र केवलं स्वाध्याय अध्ययन संस्कृत स्वाध्यायस्य एव तत्र प्रसंगः नास्ति। एमन्ये पूर्वपक्ष अस्य अस्मिन् विषये शंका उत्थापितम् सामर्थ्याविशेषात्। अतएव विहारो लौकिकानाम् अर्थं साधयेत् प्रभुत्वात् इति द्वादशाध्यायाधिकरणे आधान संस्कृतानाम् अग्नीनां विनियोगापेक्षायां लौकिकाग्नि साध्यतया संभवत् उपायांतरेषु लौकिकेषु पचन दहन प्रकाशनादिषु विनियोगः पूर्वपक्षितः। पूर्वपक्षेण अत्र उदाहरणं दीयते यत् विहारो लौकिकानाम् अर्थं साधयेत् प्रभुत्वादिति। द्वादशाध्यायाधिकरणे आधान संस्कृतानाम् अग्नीनां विनियोगापेक्षायां तत्र विनियोगः भवति होमादौ अपेक्षायां लौकिकाग्निसाध्यतया तेषामपि उपायांतरेषु लौकिकेषु पचन दहन प्रकाशनादिषु अपि विनियोगः पूर्वपक्षितः। तन्निरासार्थमेव हि तदधिकरणं न तु स्थालीपाकादि स्मार्तसाधारण्य शंका निरासार्थं तेषु औपासनाग्निकर्तव्यतया उत्पन्नेषु पदहोमादिषु इव विनियोग शंका अनवकाशात्। आधान संस्कृतस्य अग्नेर्वाचनिक विनियोगैः निराकांक्षीकरणात् तत्र पूर्वपक्ष न्याय निरासे अपि अत्र तदभावात् पूर्वपक्ष न्याय एव अवतिष्ठते। पूर्वपक्ष न्यायः न्यायः उपायांतरेषु पूर्वपक्ष न्यायः भवति पौरुषेय ग्रंथादि उपायांतरेण अपि अयं विनियुज्यत एव इति पूर्वपक्षः। अयं नाम अर्थज्ञानम्। अर्थज्ञानं कथं विनियुज्यते यथा अत्र उक्तं वेदार्थ संग्राहक पौरुषेय ग्रंथादि उपायांत। धर्मशास्त्रं पौरुषेयम् अपौरुषेयम्? धर्मशास्त्रं पौरुषेयम्। धारणं धर्मशास्त्रस्य वेदानां धारणं तथा तत्र धान्यं यशः आयुष्यं पुण्यं स्वर्ग अपवर्ग इति फलसाम्यात् धर्मशास्त्रात् अस्माकं
उपदेशसाहस्र्याम् एवं प्रोक्तं स्मृत्यादिभिः लब्धपरमात्मलक्षणो वा स्मृत्यादिभिर्लब्धपरमात्मलक्षणः वा तत्र स्मृत्यादिभिः अपि येन परमात्मलक्षणं ज्ञातं तस्यापि आत्मज्ञाने अधिकारः। धारणापारायणादिका तत् पूर्वपक्षितः विनियोगः, तत्र पचनदहनप्रकाशनादिषु अपि विनियोगः पूर्वपक्षितः। यथा आधानसंस्कृताग्नीनां तस्मिन् पचनदहनप्रकाशनादिकं ये तत्र पचनं स्थालीपाके किं भवति, तत्र किं भवति, अष्टकपालान् पुरोडाश, तत् तस्मिन्नेव वह्नौ ये आहिताग्नौ एव पच्यन्ते, अन्यत् आहिताग्नौ कथं ये दिवाकरमहाभाग तत्र पचनं दहनं प्रकाशनं तत्सर्वं तत्रैव भवति। प्रकाशनं तेषु तद्वत् उपायान्तरेषु लौकिकेषु अपि विनियोगः पूर्वपक्षः तन्निरासार्थं तत् यत् पूर्वपक्षिणा एतावता यत् प्रतिज्ञातं तस्य निरासार्थं तन्निरासार्थम् एव हि तदधिकरणं, न तु स्थालीपाकादि स्मार्त साधारण्यशङ्का निरासार्थम्। स्मार्त स्थालीपाके श्रौत होमः स्मार्त, ये स्मार्तानां पक्षे किं भवति, तन्निरासार्थम् एव तदधिकरणं, न तु स्थालीपाकादि स्मार्त साधारण्यशङ्का निरासार्थं तेषु उपासनाग्निकर्तव्यताया उत्पन्नेषु पदहोमादिष्विव विनियोगशङ्का अनवकाशात्। यथा उपासना कर्तव्यतया यत् पदहोमादि यत् आपतति तद्वत् तत्र विनियोगशङ्कायाः तत्र अवकाशः नास्ति। अत्र तत्रापि विनियोगः यथावत् भवति। आधानसंस्कृतस्य अग्नेर्वाचनिकविनियोगैः निराकाङ्क्षीकरणात् तत्र पूर्वपक्षन्यायनिरासी अपि यत्र तदभावात् पूर्वपक्षन्याय एव अवतिष्ठति। अपि च पद तदर्थावधारणात् धारणादिद्वारा अर्थज्ञानैक उपायानां पद तदर्थावधारणादिद्वारा पद तदर्थावधारणं व्याकरणद्वारा अर्थज्ञानैक उपायानां वेदाध्ययन काले अध्येतव्यानां व्याकरणादीनां वेदांगत्वात् अन्यथा अनुपपत्या अपि अधीतस्वाध्यायस्य अपि अर्थज्ञाने विनियोगः सिद्ध्यति। अध्येतव्यानाम् अत्र वेदाध्ययनकाले अध्येतव्या वेदाध्ययन समकालिकम् एव व्याकरणाध्ययनम् अपि स्यात् इति वैयदीक्षितस्य मतम्। वेदांगत्वात् अन्यथा अनुपपत्या अपि अधीतस्वाध्यायस्य अर्थज्ञाने विनियोगः सिद्ध्यति। अन्यथा अनुपपत्यापि अधीतस्वाध्यायस्य अपि अर्थज्ञाने विनियोगः सिद्ध्यति। वेदांगत्वात् व्याकरणाध्ययनं विना अर्थज्ञाने विनियोगः न सिद्ध्यति। अध्ययनकाले यदि व्याकरणस्य अध्ययनमपि भवति तत्र वेदाध्ययनात् परम् अर्थज्ञान विनियोगमपि सिद्ध्यति। तत्र अकिंचितकरस्य अंगत्वायोगात् नित्ये वेदस्वरूपे अनुपकाराणां तेषां फलोपकारकत्वस्यैव वक्तव्यत्वात् च यदि वेदस्वरूपे तेषाम् उपकारित्वम् एव न भवति, नो चेत् तेषाम् अंगत्वायोगात् यदि अकिंचितकरम् अर्थज्ञाने समर्पकत्वं नास्ति, अकिंचितकरत्वात् तो नित्य वेदस्वरूपे तेषाम् उपकारित्वाभावात् फलोपकारकत्वस्यैव वक्तव्यत्वात् च तेषाम् एव अंगानाम् एवं च अंगाध्ययनं स्वाध्यायात् आपाततो ज्ञानस्य तन्निर्णय एव पुरुषार्थावगतेः चोत्पादनेन तन्निर्णयेषाम् उत्पादयति।
अंगाध्ययनं स्वाध्यायात् आपततो ज्ञानस्य तन्निर्णय एव पुरुषार्थावगतेश्च उत्पादनेन निर्णिनीशाम् उत्पादयति। तस्य स्वाध्यायात् यद् ज्ञानम् आपतति तस्य निर्णये तात्पर्यनिर्णये यद्वा तात्पर्यनिर्णये एव मुख्यं पदार्थनिर्णयं वा तस्य निर्णय एव निर्णये पुरुषार्थावगतेः उत्पादनेन चकारेण निर्णय ज्ञानस्य तन्निर्णय एव पुरुषार्थावगतेश्च उत्पादनेन तन्निर्णिनीशाम् उत्पादयति। निर्णेतुम् इच्छा तस्य तात्पर्यं निर्णेतुं यद्वा यथार्थं निर्णेतुम् इच्छां जनयति। किम् अंगाध्ययनं व्याकरणाध्ययनं सा च न्याय विचारमन्तरेण वेदात् तदर्थनिर्णयासम्भवात् तन्निर्णयार्थं विचिचारयिषाम् उत्पाद्य विचारे प्रवर्तयति इति अध्ययनविधेर् अक्षरग्रहणपर्यन्तत्वेपि नियमेन विचारे प्रवृत्तिः सिद्ध्यति। मुख्यतस्तु तव्य इत्यस्य अक्षरग्रहण एव तावत् फलं प्रोक्तं, किन्तु सा निर्णिनीशा च न्यायविचारमन्तरेण वेदात् तदर्थनिर्णयासम्भवात्। पदार्थज्ञानं व्याकरणेन भवति इति साधु, किन्तु न्यायविचारं विना वेदात् तदर्थनिर्णयासम्भवात् तन्निर्णयार्थं विचिचारयिषाम् यथा स्वाध्यायात् पुरुषार्थावगतेरुत्पादनेन तन्निर्णिनीशाम् उत्पादयति। अध्ययनम् अत्र अंगत्वं मुख्यत्वात् व्याकरणाध्ययनं निर्णिनीशाम् उत्पादयति, तथैव न्यायविचारः विचिचारयिषाम् उत्पादयति। विचारयितुम् इच्छा विचिचारयिषा ताम् उत्पादयति, तस्य उत्पादनेन विचारे प्रवर्तयति इति अध्ययनविधेः अक्षरग्रहणपर्यन्तत्वेपि नियमेन विचारे प्रवृत्तिः सिद्ध्यति। तो अध्ययनविधि अक्षरग्रहणम्, अध्ययनविधेः फलम् अक्षरग्रहणम्, अक्षरग्रहणफलं भवति अर्थावगति, अर्थग्रहणम्, अर्थस्य फलं भवति विचारः। अनेन मन्ये इहापि पूर्वपक्ष एव तावत् भवति व्याकरणेन, तात्पर्यं विचारः भवति न्यायेन। तेन निर्णिनीशाम् उत्पादयति, अंगः व्याकरणं निर्णिनीशाम् उत्पादयति और न्यायेन विचिचारयिषाम् उत्पादयति। व्याकरणेन पदस्य अर्थावबोधनं भवति। व्याकरणविषयेण संभवात् केवलं तत्र पुरुषावगतेः अर्थज्ञानम् एव भवति, तद् निर्णयः न भवति, निर्णयः न भवति। सा च न्यायविचारमन्तरेण वाजीः तत्र वाजीपदं क्वचित् सूर्यं क्वचिदन्नं क्वचित् अश्वमेधः आक्रम्य वाजिन् पृथिवीमग्निमिच्छा रुचास्त्वम् इत्यादि मंत्रेषु वाजिपदस्य को अर्थः इति तत्र निरुक्त तत्र प्रसिद्धपदत्वात् येषां व्याकरण अंगस्य अत्र गतिः नास्ति नास्ति। बहुषु अर्थेषु सत्सु अस्मिन् प्रसंगे कः अर्थः सुसंगतम् इति तु विचिचारयिषा न्यायेनैव भविष्यति। न्यायेन एवं नियमेन विचारे प्रवृत्तिः सिद्ध्यति। एतत् सर्वं स्वाध्याय संस्कारोऽध्ययनम् इति पक्षम् अनुवदतो अंगाध्ययनाद् आपात प्रतीत्यादिकं पदतश्च भाष्यकारस्य हृदयस्थितम् उन्नीयते। एतत् सर्वं पक्षम् अनुवदतो अंगाध्ययनाद् आपात प्रतीत्यादिकं पदतः भाष्यकारेण अंगाध्ययनेन अंगाध्ययनेन आपाततः पदार्थमात्र प्रतीतेः
सांगाध्ययनेन आपाततः पदार्थस्यैव ग्रहणं भवति, अर्थग्रहणं भवति। तदनु ब्रह्मस्थूलोपासना ज्योतिष्ठा इत्यादि वाक्यानां परस्पर विरोधाभास इत्यादीनां येषां निर्णयः कथं भविष्यति? विचारेण। विचिचारेषा जन्यते न्यायेन। तत्सर्वं भाष्यकारस्य हृदयस्थितं मुन्नीयते। एतेन व्याकरणादीनाम् अंगत्वात् अंगत्व अन्यथा अनुपपत्या अध्ययनस्य अर्थज्ञानफलकत्वम् अंगीकर्तव्यम् इति शंकापि निरस्ता। वेदांगत्वं हि तेषाम् उच्यते, न तु अध्ययनांगत्वम्। ये अनेन अप्पय्यदीक्षित महाभागाः भाष्यकार मतम् एव तावत् तत्र व्याख्यातवान्, स्वपार्श्वात् किमपि न नियोजितम्। वेद स्वाध्यायस्य स्वाध्याय संस्कार अंगानां वेदांगानां अध्ययनांगत्वं नास्ति, किन्तु वेदांगत्वम्। श्रीचरणः अत्र एतत् सर्वं स्वाध्याय संस्कारोऽध्ययनम् इति पक्षम् अनुवदतः अंग अध्ययन अध्ययनात् आपात प्रतीत्यादिकं वदतश्च भाष्यकारस्य हृदयस्थितम् उन्नीयते। एतेन तत्र भाष्यकारेण यत् प्रोक्तं सांगाध्ययनेन आपाततः पदार्थमात्र प्रतीतेः, तत्र अक्षरग्रहणमात्र पर्यवसायित्वं स्वाध्यायस्य अध्ययनविधेः तथा विचारयोः न प्रवृत्त्य संभवः। क्रमनियमः तत्र विचारयोः प्रवृत्तिः न संभवः, अर्थात् विचारयोः प्रवृत्तिः संभवति। कथं भवति? सांगाध्ययनेन आपाततः पदार्थमात्र प्रतीतेः। अंगं विना अध्ययनेन केवलम् अक्षरग्रहणं भवति। अध्ययनेन आपाततः पदार्थमात्र प्रतीति। तत्र अंगस्य अंगानाम् अन्यथा अनुपपत्तिः अत्र भवति, किन्तु पदार्थमात्र प्रतीतेः। तदनन्तरं पदार्थमात्र प्रतीतेः विरोधाभासं पश्यन् तद्विचारे पुरुषाकांक्षी पुरुषः स्वयमेव प्रवर्तते। अर्थग्रहणं भवति, अक्षरग्रहणं, तदनन्तरम् अर्थग्रहणं, तदनन्तरं भवति विचारः। प्रसङ्गः क्रमनियमः कस्य वर्तते? पूजितविचारयोः, कर्मविचारयोः, ब्रह्मविचारयोः क्रमनियमः अत्र स्वीक्रियते, न क्रमनियमः अभिक्रमनियमः। अन्यथा अध्ययन संस्कृत वेदजन्यार्थ ज्ञानोपयोगित्वा संभवेन वेदांगत्व अनिर्वाहात्। यदि अंगाध्ययनस्य अर्थज्ञानपर्यन्तत्वं न स्वीक्रियते तर्हि किं भविष्यति? अध्ययन संस्कृत वेदजन्यार्थज्ञानयोः अध्ययन संस्कृत वेदजन्य अक्षरग्रहणम् अर्थज्ञानोपयोगित्वा संभवेन। तेन अर्थज्ञानोपयोगित्वं तादृशस्य अध्ययनस्य न भविष्यति। असंभवेन वेदांगत्वा निर्वाहात्। तो तेन किं भविष्यति? व्याकरणादीनां वेदांगत्वम् एव नावशिष्यति। कथं वेदांगत्वं? यदि अर्थपर्यन्तत्वम् अस्य अंगाध्ययनस्य अर्थज्ञानपर्यन्तत्वम् अवश्यम् अंगीकरणीयम्। वादिना आक्षेप्यते कि अंगाध्ययनस्य अर्थज्ञानपर्यन्तत्वम् अवश्यम् अंगीकरणीयम्। इहापि अर्थात् तव्य इति पदेन व्याकरणाध्ययनपूर्वकम् अर्थज्ञानपर्यन्तं स्वाध्यायोऽध्येतव्यः इत्यस्य विधिः स्वीकार्य। यदि एवं न क्रियते तो अन्यथा अध्ययन संस्कृत वेदजन्य अर्थज्ञानोपयोगित्वा संभवेन व्याकरणस्य वेदांगत्वं न सेत्स्यति।
तो यदि व्याकरणस्य अंगत्वं न स्यादिष्यति अध्ययन संस्कृत वेदजन्य अर्थज्ञानोपयोगित्वं यदि नास्ति तर्हि अंगत्वम् एव न स्यादिष्यति। वेदांगत्वा अनिर्वाहात् ततश्चंगाध्ययनवत् वेदाध्ययनम् अपि अर्थज्ञानपर्यन्तं स्यात् इति पूर्वपक्षः। अंगाध्ययनं व्याकरणाध्ययनम् अपि वेदाध्ययनम् अपि अर्थज्ञानपर्यन्तं स्यात्। अद्य रामसलाई महाभागा अनागतः येषां मते वेदाध्ययनं अंगाध्ययनं विशेषतया व्याकरणाध्ययनम् अपि अर्थज्ञानपर्यन्तं स्यात्। भाष्ये ब्रह्मराशि इति पदेन अयोन इत्यादि सूत्राणाम् अपि ब्रह्मराशि इति पदेन उल्लेखः नाम्ना उल्लेखः वर्तते इति तच्च अत्र अयोन इत्यादि ब्रह्मराशिं ये किं श्रावयेत् ब्रह्मराशिं श्रावयेत् ब्रह्मराशिं अस्य अपि अध्ययनविधि अधीनम् एव एतेषां पाठः भवति। अतएव अंगवत् वेदाध्ययनम् अपि अर्थज्ञानपर्यन्तं स्यात्। स्वाध्यायो ध्येतव्य इत्यत्र तव्य प्रत्ययस्वारस्याति लङ्घनम् अपि वेदांगानि समस्तानि कृष्णपक्षेषु संपठेद् इत्यत्र द्वितीया विभक्ति स्वारस्याति लङ्घनवत् एव स्यात् इति चेत् न। स्वाध्यायो ध्येतव्य इत्यस्मिन् तव्य प्रत्ययस्वारस्य अतिलङ्घनम्। स्वाध्यायो ध्येतव्यः अत्र तव्य प्रत्ययः वर्तते। अध्येतव्य इत्यस्मिन् तस्य अतिलङ्घनम् अतिवर्तनं कथं भवति? यथा वेदांगानि समस्तानि कृष्णपक्षेषु संपठेत् इत्यत्र द्वितीया विभक्ति स्वारस्यातिलङ्घनम्। कृष्णपक्षेषु संपठेत् इत्यत्र द्वितीया विभक्ति स्वारस्य अतिलङ्घनवत् एव स्यात् इति चेत् न प्रयाजशेषेण अभिंषि अभिधारयति इत्यत्र प्रयाजशेष प्रातिपादिकानुसारेण द्वितीया विभक्ति अवगत प्राधान्यस्य त्यागेपि तृतीया विभक्ति अवगत गुणभावस्य गुणभावस्य एव वेदांगानि इति स्मृतौ अंग प्रातिपदिकानुसारेण द्वितीया विभक्ति अवगत प्राधान्यस्य त्यागेपि स्वाध्याय विधि वाक्य गत तव्यप्रत्ययस्वारस्य त्यागे कारणाभावात् नित्यस्वारस्य एक मतान्तरे कथयति यत् स्वाध्यायो अध्येतव्य इति तव्य प्रत्ययस्य स्वारस्य अतिलङ्घनं स्वारस्य स्वरसतोपि तव्य प्रत्ययस्य यो अर्थः आगच्छति तस्य अतिलङ्घनं किं वर्तते? बहुलं छन्दसि व्यत्ययो बहुलं छन्दसि इत्यादि रीत्या वेदांगानि स्मृतौ अंगप्रतिपादिकानुसारेण द्वितीया विभक्ति अत्र प्रजाशेषेण हवींषि अभिधारयति किं लिखितं भवतां? अभिधारयति धकारः घ एव वर्तते। अभिधारयति प्रयाजशेषेण हवींषि इति द्वितीयायाः किं तृतीया विभक्ति अवगतगुणभावस्यैव वेदांगानि इति वेदादंगानि इति स्मृतौ अंगप्रातिपादिकानुसार द्वितीया विभक्ति अवगत प्राधान्यस्य त्यागेपि स्वाध्याय विधिवाक्यगत तव्य प्रत्यय स्वारस्य त्यागे कारणाभावात्। अत्र तव्य प्रत्ययस्य स्वारस्य अतिलङ्घनस्य कश्चित् कारणं नास्ति। कारणाभावात् नित्यस्य अध्ययनस्य अर्थज्ञानपर्यन्तत्वे नियतकर्तव्यता अग्निहोत्रादि अनुष्ठानोपयोगी कर्मभाग ज्ञानार्थस्य